अथ नवमोऽध्याय ध्यानं बन्दुककाञ्चननिभां रुचिराक्षमालां पाशाङ्कुशोच्चवरदां निजबाहुदण्डेः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रमरधां विकेशमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयच्छेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुं भूयत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्ये शुचाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोऽथ मुख्यासु रसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुरः सन्दष्टुष्टपुटः क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तुमात्रभिः ततो युद्धमतीवासीत् देव्या शुम्भ निशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिववर्षतोः चिच्छेदास्ताय क्षरामस्ताभ्यां चण्डिका स्वसरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरो निशुम्भोनिशितं खड्गं चर्मचादायसुप्रभम् अताड्यान्मूर्ध्नि सिंहं देव्यावाह नमोत्तमं ताडिते वाहने देवी अक्षुरप्रेणा सिमुत्तमं निशुम्भस्य शुचिच्छेद चर्मचाप्यष्टचन्द्रकं छिन्ने चर्म अणिखड्गे च शक्तिं चिक्षे असो असुरः तामप्यस्यद्विधा चक्रे अणाभिमुखागताम् कोपाधमातो निशुम्भोऽथ शूलं जग्राहदानवः आयान्तां मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आभिध्यात् गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मद्वमागता ततः परशुहस्तं मायान्तां दैत्यपुङ्गवम् आहत्य देवीबाणोघे रपातय तभूतले तस्मिन् निपतिते भूमौ निशुम्भेभिमविक्रमे भ्रातर्यति वशं क्रुद्धः प्रययोहन् तुमम्बिकां सरथसथस तथा तयोच्चैर्गृहीतपरमायुधेः भुजेरष्टाभिरतुलेवर्याप्याशेषं बभूनभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकाराति वधूसहं पूरयामास ककुभो निजघण्टावनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादेस्तयाजितेभ महामदेः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्षमामताडयत् कराभ्यां निनादेन प्राक्स्वनास्ते तिरोहिताः
अट्टाटः समशिवं शिवदूती चकारः तेः शब्दैरसुरास्त्रेषुः शुम्भः कोपं परं ययो दूरात् मम सतिष्ठतीव याजहारां विकायदा तदा जयेत यविहितं देवीराकाशमस्थितेः शुम्भी नागत यया शक्तिर्मुक्तज्वाला तिभीषणा अयान्ति वः निकुटाभा सा निरस्ता महोल्कया सिंहनादे न शुम्भस्य व्याप्तलोकत्रयान्तरं निर्गातनिः स वनोघोरो जितवान् वनिपते शुम्भमुक्ताय चरान् देवी शुम्भस्तत्प्रहिताय चरान् चिच्छेदस्व शरैरुग्रेः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतं तदाभिहतो भूमौ मूर्च्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामाततकार्मुकः आजघान शरैर्देवीं कालीं केसरीं तथा पुनश्चक्रत वा बाहुना मयूतं दनुजेश्वरः चक्रायुधे नदीतिजस छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गार्तिनाशिनी चिच्छेदता निचक्राणि स वसरेः सा यकामश्चान् ततो निशुम्भवेगेन गदामादाय चण्डिकाम् अभ्यधावतवे हन्तुं दैत्यसेना समावृतः तस्यापतत एवाशु गदां चिच्छेदचण्डिका खड्गेन शीतधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भमरार्दनं हयदिव्याधशूलेन वेगाविदधेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निः स्रतोऽपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहसयस्व नवत ततः शिरश्चिच्छेदखड्गेन ततोऽसावपतद्भुवि ततः सिंहः चखादोग्रं दृष्ट्वाक्षुण्णशिरोधरान् असुरामस्तामस्तथा काली शिवदूती तथा परान् कौमारीशक्तिनिर्भिन्नाः केचिन्नेषु महासुराः ब्रह्माणिमन्त्रपूतेन त्वेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नापेतुस्तथा परे वाराहीतुण्डगातेन केचिच्च चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादा नवः कृतः वज्रेणचेन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्वीने सुरसुराः केचिन् नष्टा महाहवात् भक्षिताश्च परे काली शिवदूती मृगादिभिः। ओम जय जय मार्कंडेय पुराणे श्रावण के मंत्रे सत्या संतु मम यजमानस्य कामाः।